सत्ववान् सात्विकः सत्यस् सत्ववान् सात्विकः सत्यस् सत्यधर्मपरायणः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः प्रियकृत्प्रीतिवर्धनः सत्ववान् सात्विकः सत्यस् सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिस् सुरुचिर्हुतभुग्विभुः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यस् सवितारविलोचनः सवितारविलोचनः विहाय सगतिर्ज्योतिस् सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यस् सवितारविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सत्ववान् सात्विकः सत्यस् सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिस् सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यस् सवितारविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः